त्वमस्मिन् कार्यनिर्योगी प्रमाणं हरिसत्तमा हनुमान् यत् नमस्ताय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगी प्रमाणं हरिसत्तमा हनुमान् यत् नमस्ताय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगी प्रमाणं हरिसत्तमा हनुमान् यत् नमस्ताय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगी प्रमाणं हरिसत्तमा हनुमान् यत् नमस्ताय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगी प्रमाणं हरिसत्तमा हनुमान् यत् नमस्ताय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगी प्रमाणं हरिसत्तमा हनुमान् यत् नमस्ताय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगी प्रमाणं हरिसत्तमा हनुमान् यत् नमस्ताय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगी प्रमाणं हरिसत्तमा हनुमान् यत् नमस्ताय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगी प्रमाणं हरिसत्तमा हनुमान् यत् नमस्ताय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगी प्रमाणं हरिसत्तमा हनुमान् यत् नमस्ताय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगी प्रमाणं हरिसत्तमा हनुमान् यत् नमस्ताय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगी प्रमाणं हरिसत्तमा हनुमान् यत् नमस्ताय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगी प्रमाणं हरिसत्तमा हनुमान् यत् नमस्ताय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगी प्रमाणं हरिसत्तमा हनुमान् यत् नमस्ताय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगी प्रमाणं हरिसत्तमा हनुमान् यत् नमस्ताय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगी प्रमाणं हरिसत्तमा हनुमान् यत् नमस्ताय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगी प्रमाणं हरिसत्तमा हनुमान् यत् नमस्ताय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगी प्रमाणं हरिसत्तमा हनुमान् यत् नमस्ताय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगी प्रमाणं हरिसत्तमा हनुमान् यत् नमस्ताय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगी प्रमाणं हरिसत्तमा हनुमान् यत् नमस्ताय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगी प्रमाणं हरिसत्तमा हनुमान् यत् नमस्ताय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगी प्रमाणं हरिसत्तमा हनुमान् यत् नमस्ताय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगी प्रमाणं हरिसत्तमा हनुमान् यत् नमस्ताय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगी प्रमाणं हरिसत्तमा हनुमान् यत् नमस्ताय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगी प्रमाणं हरिसत्तमा हनुमान् यत् नमस्ताय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगी
प्रमाणं हरिसत्तमा हनुमान् यत् नमस्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगी प्रमाणं हरिसत्तमा हनुमान् यत् नमस्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगी प्रमाणं हरिसत्तमा हनुमान् यत् नमस्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगी प्रमाणं हरिसत्तमा हनुमान् यत् नमस्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगी प्रमाणं हरिसत्तमा हनुमान् यत् नमस्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगी प्रमाणं हरिसत्तमा हनुमान् यत् नमस्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगी प्रमाणं हरिसत्तमा हनुमान् यत् नमस्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगी प्रमाणं हरिसत्तमा हनुमान् यत् नमस्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगी प्रमाणं हरिसत्तमा हनुमान् यत् नमस्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगी प्रमाणं हरिसत्तमा हनुमान् यत् नमस्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगी प्रमाणं हरिसत्तमा हनुमान् यत् नमस्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगी प्रमाणं हरिसत्तमा हनुमान् यत् नमस्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगी प्रमाणं हरिसत्तमा हनुमान् यत् नमस्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगी प्रमाणं हरिसत्तमा हनुमान् यत् नमस्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगी प्रमाणं हरिसत्तमा हनुमान् यत् नमस्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगी प्रमाणं हरिसत्तमा हनुमान् यत् नमस्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगी प्रमाणं हरिसत्तमा हनुमान् यत् नमस्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगी प्रमाणं हरिसत्तमा हनुमान् यत् नमस्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगी प्रमाणं हरिसत्तमा हनुमान् यत् नमस्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगी प्रमाणं हरिसत्तमा हनुमान् यत् नमस्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगी प्रमाणं हरिसत्तमा हनुमान् यत् नमस्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगी प्रमाणं हरिसत्तमा हनुमान् यत् नमस्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगी प्रमाणं हरिसत्तमा हनुमान् यत् नमस्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगी प्रमाणं हरिसत्तमा हनुमान् यत् नमस्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगी प्रमाणं हरिसत्तमा हनुमान् यत् नमस्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगी प्रमाणं हरिसत्तमा हनुमान् यत्
यत्नमस्ताय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगी प्रमाणं हरिसत्तमा हनुमान् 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 यत्नमस्ताय दुःखक्षयकरो भव।
त्वमस्मिन् कार्यनिर्योगी प्रमाणं हरिसत्तमा हनुमान् यत् नमस्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगी प्रमाणं हरिसत्तमा हनुमान् यत् नमस्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगी प्रमाणं हरिसत्तमा हनुमान् यत् नमस्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगी प्रमाणं हरिसत्तमा हनुमान् यत् नमस्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगी प्रमाणं हरिसत्तमा हनुमान् यत् नमस्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगी प्रमाणं हरिसत्तमा हनुमान् यत् नमस्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगी प्रमाणं हरिसत्तमा हनुमान् यत् नमस्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगी प्रमाणं हरिसत्तमा हनुमान् यत् नमस्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगी प्रमाणं हरिसत्तमा हनुमान् यत् नमस्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगी प्रमाणं हरिसत्तमा हनुमान् यत् नमस्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगी प्रमाणं हरिसत्तमा हनुमान् यत् नमस्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगी प्रमाणं हरिसत्तमा हनुमान् यत् नमस्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगी प्रमाणं हरिसत्तमा हनुमान् यत् नमस्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगी प्रमाणं हरिसत्तमा हनुमान् यत् नमस्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगी प्रमाणं हरिसत्तमा हनुमान् यत् नमस्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगी प्रमाणं हरिसत्तमा हनुमान् यत् नमस्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगी प्रमाणं हरिसत्तमा हनुमान् यत् नमस्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगी प्रमाणं हरिसत्तमा हनुमान् यत् नमस्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगी प्रमाणं हरिसत्तमा हनुमान् यत् नमस्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगी प्रमाणं हरिसत्तमा हनुमान् यत् नमस्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगी प्रमाणं हरिसत्तमा हनुमान् यत् नमस्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगी प्रमाणं हरिसत्तमा हनुमान् यत् नमस्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगी प्रमाणं हरिसत्तमा हनुमान् यत् नमस्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगी प्रमाणं हरिसत्तमा हनुमान् यत् नमस्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगी प्रमाणं हरिसत्तमा हनुमान् यत् नमस्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगी
प्रमाणं हरिसत्तमा हनुमान् यत् नमस्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगी प्रमाणं हरिसत्तमा हनुमान् यत् नमस्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगी प्रमाणं हरिसत्तमा हनुमान् यत् नमस्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगी प्रमाणं हरिसत्तमा हनुमान् यत् नमस्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगी प्रमाणं हरिसत्तमा हनुमान् यत् नमस्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगी प्रमाणं हरिसत्तमा हनुमान् यत् नमस्ताय दुःखक्षयकरो भव त्वमस्मिन् कार्यनिर्योगी प्रमाणं हरिसत्तमा हनुमान् यत् नमस्ताय दुःखक्षयकरो भव